असौ नासावंशस्तु हि न गिरिवंशध्वजपटे त्वदीयो नेदीय फलतु फलमस्माकमुचितम् त्यारक्तायास्तव सुदति दन्तश्चतरुचेः प्रवक्ष्ये सादृश्यम् जनयतु फलम् विद्रुमलता न बिम्बम् तद्बिम्बम् प्रतिफलन ज्योत्स्नाजालम् तव चन्द्रस्य पिबता चकोराणामासीदति दिरसतया चञ्चु जडिमा आतस्ते सी शङ्काञ्जि गीया अविश्रान्तम् पत्युर्गुणगणकथा म्रेडन जपा जपा पुष्पश्चाय तव जननि जिह्वा जयति सा यदग्रासीनाय स्फटितदृष्ट पुषा रणे जित्वा दैत्यानपहृत शिरस्तैः कवचिभिः निवृत्तैश्चण्डांशत्रिपुरहर निर्मालि वदनताम्बूलकवलाः विपञ्चा गायन्ति विविधमपदानं पशुपतेः त्वया रक्ते वक्तुम् ष्टम् तु हि न गिरिनावत्सलतया गिरीशेनोदस्तम् ुबुकमौपम्यरहितम् भुजालेषान्नित्यम् पुरदमयितु कण्डकवती तव ग्रीवाधत्ते मुखकमलनाल श्रियमियम् स्वतश्वेताकाल यध दोहारलतिका गले रेगासिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानब्धप्रगुणगुणसङ्ख्या प्रतिभुवः मृणाली मृद्वीनां तव भुजलतानाम् चतसृणा चतुर्भिः सौन्दर्यम् सरसि जवसौति वदनैः नखेभ्यः सन्त्रस्य प्रथममदना र्पणधिया